राष्ट्रीय संगोष्ठ्याः विषयः अस्ति संस्कृतस्य कृते वैदिक वाङ्मयस्य च कृते महर्षि दयानंद महाभागस्य योगदानम्। वयं सर्वे महर्षि दयानंदस्य अनुसर्तारः, समर्थकाः, प्रशंसकाः, महर्षि दयानंद निर्देशित नियमानां आचरणकरणे प्रयत्नं कुर्वाणाः जनाः। एतादृशाः वयं गौरवान्विताः भवामः यत् वयं भारतीय संस्कृतेः मूलेन साक्षात् सम्बद्धाः। सत्य सनातन वैदिक धर्मस्य मूलेन साक्षात् सम्बद्धाः। यतः वयं संस्कृत भाषया परिचिताः, वयं वेद मंत्रैः परिचिताः, वेद मंत्रस्य उच्चारणं कुर्मः, वेद मंत्राणाम् अर्थं जानीमः। इतः सौभाग्यं किं भवतु यतः साक्षात् परमेश्वरस्य उपदेशभूतः वेदः अस्माकं ज्ञातः भवति। तस्य वेदस्य मंत्राणाम् उच्चारणं वयं कुर्मः, तस्य अर्थं च ज्ञातुं वेदांगानां विषये परिश्रमं कुर्मः। इतः महद्भाग्यं न किमपि संभवति। यतः यदि भारतीय इतिहासं वयं वीक्षामहे चेत् सहस्रशः वर्षेभ्यः या वेदविद्या लुप्तप्राया आसीत्, या वेदविद्या चर्चागता न भवति स्म, यस्याः वेदविद्यायाः ज्ञानेन शून्याः अपि वेदं जानीमः इति घोषणं कुर्वन्ति स्म, तादृशे समये आर्य समाजस्य प्रवर्तकाः महर्षि दयानंद सरस्वती वर्याः वेदानां पुनः आविर्भावम् अस्यां पुण्यधरायां कृतवन्तः। वेदाः तु प्रायः लुप्तप्रायाः आसन् तस्मिन् समये। वेदानां विषये न कश्चित् चर्चां करोति स्म। केवलं संस्कृत अध्ययनं, लौक्य संस्कृत अध्ययनमेव भवति स्म। यदि कुत्रचित् भवति स्म, महत्सु गुरुकुलेषु भवति स्म तस्मिन् समयेपि। तदा सर्वप्रथमं यदि प्राचीनतां प्रति गच्छन्तु इति कश्चित् सर्वसमर्थतया उद्घोषणं कृतवान् चेत् सः महर्षि दयानंद सरस्वती वर्यः एव। ततः पूर्वं निश्चयेन वयं वक्तुं शक्नुमः राजा राम मनोहर रायः आसीत्, राजा मोहन राय महोदयः, सः उपनिषदः प्रति गच्छन्तु इति उद्घोषणां कृतवान्। परं ततोपि ज्ञानपूर्णं वेदं प्रति गच्छन्तु इति सर्वत्र यः डिण्डिमं घोषं कृतवान् सः तु महर्षि दयानंद वर्यः। वयं विचारयितुं शक्नुमः यत् तस्मिन् समये कीदृशी स्थितिः आसीत्। विदेशी जनानां परिपालनम् आसीत्, सर्वत्र विदेशी मतानां प्रभावः आसीत्। कुत्रचित् सत्य सनातन वैदिक धर्मस्य चर्चायाः करणे अपि भीतिः आसीत् जनानाम्। इदानीं तु वयं स्वतन्त्राः, वयं स्वविचारान् सर्वत्र प्रस्तोतुं शक्नुमः। परं तस्मिन् समये कीदृशी स्थितिः आसीत्? आङ्ग्लजनानां शासनम् आसीत्, बहुत्र राज्येषु म्लेच्छानां शासनम् आसीत्, अन्यत्र क्रीस्त जनानां ये धर्माधिकारिणः आसन् तेषां प्रभावः आसीत्।
तस्मिन् समये महर्षि दयानंद सरस्वती वेदानां विषये स्पष्टं विषयं प्रस्तुतवान्। एवं भारतीय इतिहासे कदाचित् न अभवत्। सहस्रेषु वर्षेषु 2000 वर्षेभ्यः तु अस्माकं पराधीनता आसीत्। अर्थात् सर्वत्र भारतवर्षे कदाचिदपि संपूर्णा पराधीनता नासीत्, परं तत्र तत्र स्थानेषु पराधीनता आसीत्। पराधीनता कारणात् अस्माकं भारतीय जनानां हीन भावना संवृत्ता। वयं हीनाः, विद्यारहिताः, न किमपि कर्तुं शक्नुमः, कस्मिन्नपि क्षेत्रे वयं कौशलं न प्राप्तवन्तः स्मः, किमपि कौशलं नास्ति अस्माकम् इत्येवं भावना सर्वत्र प्रसृता आसीत्। तस्मिन् समये महर्षि दयानन्दवर्यः उक्तवान्, वयं हीन भावनया युक्ताः न भवेम, यतः अस्माकं यः इतिहासः अस्ति सः महान् उज्ज्वलः अस्ति, आलोकयुतः अस्ति। अस्माकं ऋषयः, अस्माकं मुनयः, अस्माकं आचार्याः, अस्माकं शास्त्रकाराः सर्वस्मिन् जगति विद्यानां प्रसारं कृतवन्तः। सर्वासां विद्यानां मूलं वेदः विद्यते। वेदस्य आचार्याः एव सर्वस्मिन् जगति विद्यानां प्रसारं कृतवन्तः। एतादृशस्य मतस्य अभिव्यक्तिः तादृशे समये संभवः आसीत् वा? न संभवमेव। परं महर्षि दयानन्दस्य तादृशं व्यक्तित्वं, सः वास्तविकतायां शोधकर्ता आसीत्। इदानीं वयं सर्वत्र विश्वविद्यालयेषु शोधस्य विषये चर्चां कुर्मः, परं वास्तविकः शोधकर्ता महर्षि स्वामी दयानंद सरस्वती एव आसीत्। इदानीमेव महाशयेन प्रोक्तं यत् महर्षि दयानन्देन कथितम्, अहं 3000 ग्रन्थान् प्रमाणत्वेन स्वीकरोमि इति। तो इदानीं तु वयं 100 ग्रन्थान् न पठामः, 50 ग्रन्थान् न पठामः, 3000 ग्रन्थानां चर्चां कृतवान्। ब्रह्मणा प्रभृति जैमिनि महर्षि पर्यन्तं ये आचार्याः ऋषयः अभूवन्, तेषां मतानि अहं प्रमाणत्वेन अङ्गीकरोमि, सः उदघोषयत्। कीदृशं व्यक्तित्वं महर्षि दयानन्दस्य। तस्मिन् समये पश्यन्तु भवन्तः, पाश्चात्यानां विदुषां प्रभावः भारतवर्षे महान् आसीत्। सर्वे वदन्ति स्म, ओ मैक्स मूलर एवं जनः, एवं विद्वज्जनः वर्तते। तादृक् विद्वज्जनः कश्चित् सम्भवति वा? संस्कृतज्ञः तादृशः नास्ति चेत् महर्षि दयानन्दः किम् उक्तवान् मैक्स मूलर विषये? मैक्स मूलर इति नाम स मोक्षमूलरः इति उक्तवान्। स उक्तवान्, निरस्ते पादपे देशे एरण्डोऽपि द्रुमायते इति। अर्थात् यत्र विद्वज्जनो नास्ति श्लाघ्यस्तत्राल्पधीरपि। यत्र विद्वज्जनो नास्ति श्लाघ्यस्तत्राल्पधीरपि निरस्ते पादपे देशे एरण्डोऽपि द्रुमायते। अर्थात् ते पाश्चात्याः अतः संस्कृत विद्वांसः दृश्यन्ते, अनुभूयन्ते, यतः तत्रत्येषु देशेषु कश्चित् संस्कृतं न जानाति। यदि स भारतवर्षम् आगच्छेत् चेत् सामान्य यः गुरुकुल छात्रः अस्ति तेन सह अपि सः संस्कृत संभाषणं न कर्तुं शक्नुयात्। तादृशं मोक्षमूलरम् अत्रत्याः विद्वांसः महान्तं विद्वांसं मन्यन्ते स्म। तादृशानां विदुषाणां लिखितानां ग्रन्थानाम् आधारेण अस्माकम् इतिहासस्य संरचनां कुर्वन्ति स्म। अतएव भारतवर्षस्य प्रथम प्रधानमन्त्री जवाहरलाल नेहरू यः आसीत् सः अपि स्वकीय पुस्तके लिखितवान् डिस्कवरी ऑफ इंडिया इत्यत्र यत् आर्याः बहिः देशेभ्यः भारतवर्षं प्रविष्टाः।
एतदेव न लिखितवान् सः। स तु उक्तवान् आर्येभ्यः पूर्वं वार्ष्णेयाः प्रविष्टाः भारतवर्षं, तेभ्यः पूर्वम् आग्नेयाः प्रविष्टाः भारतवर्षं प्रति। एवम् अष्टविध जनानां वंशानां चर्चां स स्वकीय पुस्तके कृतवान्। तमेव अनुसरन्तः सर्वेपि इतिहासकाराः भारतवर्षस्य इतिहासम् एवं विधं कृतवन्तः। इदानीं परं सत्यार्थ प्रकाशे महर्षि स्वामी दयानंद सरस्वती किं वदति? यदि प्राचीन कालात् इदानीं पर्यन्तं येऽपि ग्रन्थाः संस्कृतस्य सन्ति तेषां वयम् अवलोकनं कुर्मः, तेषाम् अध्ययनं कुर्मः चेत् कुत्रापि तत्र अयं विषयः उल्लिखितः नास्ति यत् आर्याणाम् आगमनं पृथक् देशात् भारतवर्षं प्रति अभूत्। कस्मिन्नपि पुस्तके अस्य विषयस्य चर्चा नास्ति। अर्थात् यः एवं विध आत्मविश्वासेन वदति यत् कस्मिन्नपि पुस्तके चर्चा नास्ति, तस्य अध्ययनं कथम् अभविष्यत्, कीदृशमासीत्? यः आत्मविश्वासेन प्रामाणिकतया एतत् उपस्थापितवान् यत् आर्याणाम् आगमनं भिन्न देशेभ्यः भारतवर्षं प्रति न अभवत्, तो अस्य विषयस्य विषये वयं जानन्तोपि इदानीं सर्वेषां जनानां विषयेऽस्मिन् जागरणं कर्तुम् अशक्ताः भवामः। यतः सर्वविद्यालयेषु प्रायशः एतेषामेव भावानां प्रसारः क्रियमाणः दृश्यते। वेदभाष्यस्य विषये यत् महत् कार्यं महर्षि दयानन्दवर्येण विहितं तत्तु अवश्यमेव चर्चनीयं। तदा पूर्वं यान्यपि भाष्याणि उपलभ्यन्ते तानि भाष्यानि विशिष्टदृष्टियुतानि विद्यन्ते। याज्ञिकदृष्टिः तत्र विद्यते, कर्मकाण्डदृष्टिः तत्र विद्यते। परं महर्षि स्वामी दयानन्दवर्यः यौगिकार्थ विषयिकीं दृष्टिम् अत्र अस्माकं समक्षे उपस्थापितवान्। वेदस्य प्रतिपदं यौगिकं विद्यते। यदि वेदे गंगा, सरस्वती, यमुना, अयोध्या, रामः, कृष्णः एवं विधानि नामानि उपलभ्यन्ते चेत् तानि नामानि अस्माकम् इतिहासे विद्यमानानां महापुरुषाणाम्, अस्माकं प्रान्तेषु विद्यमानानां नदीनां तत्र उल्लेखः नावगन्तव्यः, अपि तु एतेषां पदानाम् अस्माभिः यौगिकार्थः ग्राह्यः। यदि एवं क्रियते चेत् तदैव वयम् अयं वेदः परमेश्वरस्य उपदेशभूतः अस्ति इति वक्तुं शक्नुमः। यदि तत्र वयम् इतिहासस्य विषयं पश्यामः चेत् कथं वक्तुं शक्नुमः ईश्वरस्य ज्ञानत्वेन वेदः अस्ति इति? रामः अपि वेदान् अधीतवान्, कृष्णः अपि वेदान् अधीतवान्। मनुस्मृतेः स श्लोकः उद्धृतः महर्षि दयानन्दवर्येण यत् सर्वाणि यानि नामानि सन्ति तेषां नामानां ग्रहणम् आर्याः वेदेभ्यः कृतवन्तः, न तु अत्र स्थितानां नाम्नाम् उल्लेखः वेदे विद्यते। अर्थात् तत्र इतिहासदृष्टिः नास्ति, वेदेषु केवलम् आध्यात्मिकी दृष्टिः नास्ति, तत्र ज्ञानं विज्ञानं सर्वं विद्यते। तत्र खगोल विज्ञानं विद्यते, तत्र रसायन विज्ञानं विद्यते, तत्र भौतिक विज्ञानं विद्यते। तत्र सर्वविध विज्ञानानाम् उल्लेखः अस्माभिः प्राप्यते इति कश्चित् स्पष्टतया आत्मविश्वासेन निर्द्वन्द्वभावेन यदि भारतीय समाजस्य समक्षे उपस्थापितवान् चेत् सः महर्षि दयानन्द सरस्वती। वयं सर्वे तस्य अनुयायिनः कथं विधाः? केवलं समर्थकाः, प्रशंसकाः, आचरणवन्तः अपि वा? एतदस्माभिः चिन्तनीयं चेत् यदि अस्माकम् आचरणे ते विषयाः भवन्ति येषां विषयाणां प्रसाराय प्रचाराय महर्षि दयानन्दवर्यः प्रयत्नं कृतवान् चेदेव वयं तस्य सत्यतया
अनुसर्तारः भवितुं शक्नुमः। अत्र अस्याः संस्थायाः आचार्याः ये धनञ्जयवर्याः सन्ति ते माम् उक्तवन्तः एवं विधाम् एकां संगोष्ठीं वयम् आरचयितुम् इच्छामः इति चेत् अहं तु महतीं प्रसन्नताम् अनुभूतवान्। यतोहि वास्तविकतायां वेद विद्यायाः संरक्षकत्वेन इदानीम् आर्षगुरुकुलानि एव सन्ति। यदि आर्षगुरुकुलेषु वेदांगानां पद्धत्या अध्ययनं न भवति चेत् कथं वेदानाम् इदानीमपि अस्तित्वं तथा संभवति यथा महर्षि दयानन्दवर्यः वाञ्छति स्म। तो तत्र विश्वविद्यालयेषु यद् अध्ययनं प्रचलति तत्तु महत् सामान्यं, विशिष्टम् अध्ययनं तु गुरुकुलेषु एव प्रचाल्यमानं विद्यते। अस्माभिः अवश्यमेव अयं मार्गः अनुसर्तव्यः। परमत्र एकः विषयः ध्येयः यत् महर्षि दयानन्दवर्येण यः पाठ्यक्रमः तत्र उल्लिखितः विद्यते सत्यार्थ प्रकाशे, तत्र वेदांगानि साधनत्वेन प्रोक्तानि न तु साध्यत्वेन उक्तानि। परम् इदानीं कदाचित् एवं जायमानं दृश्यते यत् सर्वत्र वेदांगानि एव साध्यत्वेन गृह्यन्ते जनैः। तो एवं न भवतु, वेदांगानि तो साधनत्वेन भवन्तु, साध्यं तु वेदः भवतु, ब्रह्म भवतु। अतः महाभाष्ये उच्यते निष्कारणो धर्मः, ब्राह्मणस्य निष्कारणो धर्मः वेदः षडङ्गोऽध्येयः इति। अतः षडङ्गानि तु साधनत्वेन भवन्तु, तत्र साध्यत्वेन वेदः भवतु। महर्षि दयानन्दस्य येऽपि विचाराः सन्ति सत्य सनातन वैदिक धर्मस्य संस्थापनस्य प्रसारस्य प्रतिष्ठापनस्य सर्वेषां मानवानां कृते मार्गदर्शकत्वेन, तदर्थं वयम् अवश्यं प्रयत्नं कुर्याम। तत्र विशेषतः इतिहास विषयः अस्ति यत्र आर्याः बहिः देशेभ्यः नागताः, अत्रत्याः एव निवासिनः वेदाः मनुष्याणां रचनत्वेन न सन्ति, अपितु ईश्वरोपदेशत्वेन विद्यन्ते। सृष्ट्यादौ ईश्वरेण चतुर्षु ऋषिषु तस्य ज्ञानस्य प्रसारं कृतवान्। वेदात् पूर्वं किमपि अन्य ज्ञानं नास्ति, वेदादेव ज्ञानस्य आविर्भावः अस्ति, प्रकाशः अस्ति। इदानीं विदेशी मतानि यानि सन्ति, यानि मतानि उद्घोषयन्ति यत् तेषां धर्मग्रन्थाः मतग्रन्थाः एव ईश्वरीय ज्ञानत्वेन सन्ति, अस्मिन् विषये अस्माकं स्पष्टता भवतु। कथं तेषां मतग्रन्थाः ईश्वरस्य उपदेशत्वेन न सन्ति, अस्माकं वेदाः एव ईश्वरस्य उपदेशत्वेन कथं सन्ति इति स्पष्टं ज्ञानम् अस्माकं भवतु। एतत् ज्ञानं कथं सम्भवति? स्वाध्यायेन सम्भवति। कथं सम्भवति? शास्त्राध्ययनेन सम्भवति। कथं सम्भवति? तपसा सम्भवति। चेत् अवश्यम् अस्माभिः एतत् सर्वम् आचरणीयम्। अहं तु धन्यः अस्मि यत् एवंविध परम्परायाम् अहमस्मि, भवन्तः अपि विद्यन्ते। एतद् अस्माकं सौभाग्यस्य विषयः अस्ति चेत् एतदर्थम् अस्माकं प्रयत्नः भवतु इति अहम् आशासे। सर्वेषाम् अत्र स्थितानां पूज्यानां महाभागानां कार्तज्यं विनिवेदयन् अत्रत्यानां ये आयोजकानाम् अपि अहं कृतज्ञः सन् भवतामपि धन्यवाद वितरणं कुर्वन् अहं विरमामि। धन्यवादः।